श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अस्य श्रीविश्वावसु नाम संवत्सरस्य दक्षिणायने हेमन्तऋतो मार्गशिरमासे शुक्लपक्षे अद्य प्रतिपदायां तिथौ वासराद्वासरस्तु भार्गववासरे अद्य दिवसनक्षत्रे अनुराधानक्षत्रे महानक्षत्रे वृश्चिकस्थिते श्रीसूर्ये वृश्चिकस्थिते चन्द्रे कर्कस्थिते देवगुरु मीनस्थिते शनेषु अतिकण्डयोगे भवकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारादायुषवर्धनं नक्षत्राद् हरते पापं योगाद् रोगनिवारणं करणं कार्यसिद्धिं च पञ्चकफलं त्वम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्।